तस्माद् जगनात् सर्वोत्तम समृद्धम रखदाद्यं पस्सुस्तम चक्रवाय व्यानारण्या ग्रम्यस्य से तस्माद् जगनात् श्रुतरेच सामानी जगनिरे छंद घोसी जगनिरे तस्मात् जीव तस्मात् जायत तस्मद् स्वजायन्त जयकेचो वयादतह गावो हजिकनिरे तस्वत तस्मद्जाता तम जक्रमवरहि के प्रोक्षण पुरुष जातमग्रतैन देवाय यद्यन्त साध्यरेकयस्य जय जगपुरुषं यदधूकिदाविकलमुखं किमसि आसम्बाहु किं रूपादा उचेतै ब्रह्मणमस् योगिरि अस्ति विष्णुपदानि त्रिणिपदाविचक्रमे विष्णुरूपपादव्यातौ धर्माणि धारयन्नः तेनायुप्रमाणेन पुण्यं पुण्यां दीर्घमायुरस्ति भवन्तो भवन्तो अस्तु ते पुण्यं पुण्यां दीर्घमायुः होमिदं विष्णुविचक्रमे त्रेधानि कथयपदम्बमूढमस्य पाघुसुरे स्वाहा